नलिननेत्राय वेणुवाद्य विनोदिने राधाधर सुधापान शालिने वनमालिने। यथा भवन्तः जानन्ति, केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरस्य संस्कृत सप्ताहोत्सव कार्यक्रमे शास्त्रेषु संक्रामक रोग निवारणोपायाः इति विषयम् अधिकृत्य एका राष्ट्रीय संगोष्ठी अणुप्रणाल्या आयोजिता वर्तते। अस्यां संगोष्ठ्यां बहवः वक्तारः विद्वांसः शोधपत्राणि प्रस्तुतवन्तः। तानि शोधपत्राणि अधिकृत्य मया स्वकीय अध्यक्षीय वक्तव्ये स्वटिप्पणी प्रस्तुता वर्तते। इदानीं मयापि एतद्विषये किञ्चित् वक्तव्यमिति निश्चितमासीत्। तं विषयम् अधिकृत्य मया किञ्चित् लघु शोधपत्रं प्रस्तुतं, यतः अत्र समयाभावो वर्तते। अत एव संक्षिप्य किञ्चित् प्रस्तुतव्यमिति आयोजकैः अहम् आदिष्टः। अत्र अथर्ववेदे संक्रामकरोगाः तन्निराकरणोपायाश्च इति विषयमधिकृत्य मयापि किञ्चित् वक्तव्यं वर्तते। वस्तुतः अथर्ववेदे सर्वेषां रोगाणां निदानानि निराकरण उपायाश्च वर्तन्ते इति पूर्वं यदा मया एकं शोधपत्रम् आङ्ग्लभाषया लिखितमासीत्, यूटेराइन् डिसीजेस् and their remedies in अथर्ववेद। एतत् शोधपत्रं पत्रिकासु प्रकाशितं वर्तते पूर्वं आङ्ग्लभाषया। तदानीं मया अनुभूतम् आसीत् यद् अथर्ववेदे संक्रामकरोगाणामपि निराकरण उपायाः स्युः। अत एव मया अयं विषयः स्वीकृतः। अथर्ववेदस्य इमानि अपि नामान्तराणि प्रसिद्ध्यन्ति: अथर्वाङ्गिरसः, भृग्वङ्गरिषः, भेषजानि, जातुविद्या, ब्रह्मवेदः, अंगिरसवेदश्च। अथर्ववेदस्य भेषजानि जातुविद्या चेति तस्य चिकित्साशास्त्रीयं महत्त्वं रेखाङ्कयन्ति। वस्तुतः सर्वाः शास्त्रीया विद्याः लोकविद्याश्च अथर्ववेदे समुपलभ्यन्ते। अत एव अथर्ववेदो लोकवेद इत्युच्यते। अथर्ववेदस्य गद्यपद्यात्मकः वर्तते अथर्ववेदः, यत्र 20 काण्डानि भवन्ति। 30 सूक्तानि भवन्ति। तत्र च 6,000 मन्त्राः सन्ति। अत्रत्यानि नैकानि सूक्तानि नैकेभ्यः रोगेभ्यः जीवाणुभ्यः तन्निवारणोपायेभ्यश्च समर्पितानि सन्ति। तत्सूक्तेषु संक्रामकरोगाणामपि चर्चा स्वाभाविकी। संक्रामकरोगस्य किं लक्षणम् इति जिज्ञासा भवति। वस्तुतः संक्रामकरोगः स एव उच्यते यः एकस्मात् जनात् अन्येषु जनेषु संक्रमते। अतः संक्रामकरोगी सर्वदा अन्येभ्यो दूरे तिष्ठेत्। वस्तुतः एषा प्रथा न अद्यतनीया, किन्तु अथर्ववेदस्य रचनाकालेपि आसीत्। सा च प्रथा आधुनिके काले
क्वारंटाइन इति उच्यते। अयं च क्वारंटाइन शब्दः अस्मिन्नेव वर्षे कोरोना संक्रमणकाले विशेषरूपेण चर्चायां दृश्यते, किन्तु तस्य संकेतः अथर्ववेदेपि 291-2 इत्यत्र द्रष्टुं शक्यते, यत्र ऋषिः साक्षात् औषधिं प्रार्थयति। अथो एनं वनस्पते जीवानां लोकमुन्नय इति। हे वनौषधि, रोगकारणात् अयं जनः सर्वेभ्यः पृथक् भूयः निष्क्रियः तिष्ठति। अतः इमं जनं पुनः लोकसम्पर्कयोग्यं कुरु इत्यत्र प्रार्थना वर्तते। भवतः कृपया अयं व्यक्तिः पुनरपि जनसमूहे आगच्छतु इत्येवं प्रकारेण अत्र प्रार्थना कृता वर्तते। अतएव वक्तुं शक्यते यत् संक्रामकरोगिणाम् अन्येभ्यः पृथक्करणप्रथा अथर्ववेदात् आधुनिकचिकित्साविज्ञानं यावत् तथैव प्रवर्तते यथा पूर्वमासीत्। तद्यथा अथर्ववेदे ऋषिः रोगिणं कथयति, वयं त्वां रोगहितं कुर्मः, वृद्धावस्थां यावत् स्वस्थं स्थापयामः इति। द्वितीयमण्डले 5,100 इति संख्या वर्तते। चिकित्सायोग्यता केवलम् अध्ययने परिपूर्णा न भवति, तत्र च अनुभवस्य महती आवश्यकता वर्तते। अतएव अथर्ववेदे उच्यते, अनवरतं चिकित्साकार्य कुर्वाणाः वैद्याः कुशलतां प्राप्नुवन्ति। स एव श्रेष्ठो वैद्यो भवति यः अनवरतं चिकित्साकर्मणि संलग्नो वर्तते। अथर्ववेदे जीवाणूनां कृते जातुधान शब्दोऽपि प्रयुज्यते। वस्तुतः जातुदानः नाम राक्षसो भवति। जीवाणवः अपि राक्षससदृशाः। अतएव एतन्नाम स्वीकृतम् अथर्ववेदीय ऋषिभिः। अथर्ववेदे बहुविधानां जीवाणूनां चर्चा दृश्यते। अत्र विशिष्य सुनाम दुर्नामयोः चर्चां कर्तुमिहे। यथा तत्रैको मन्त्रांशः उपलभ्यते, सुनामस्त्रयणमिच्छताम् इति। भेषजं भजं दुर्नामचाटनम् इत्यपि तत्र उक्तं वर्तते। सायणः सुनामदुर्नामयोः एवं व्याख्यां प्रस्तौति। दुर्नामः दुःखेन नमयितुं शक्यः, यथा कोरोना। इदानीं कोरोना जीवाणुः दुःखेन नमयितुं शक्यः। एतस्य कृते इदानीं निवारिका विसूचिका न निर्मिता। इदानीं वैज्ञानिकैः अस्माकं देशे अन्येषु देशेषु च चिकित्सकाः वैज्ञानिकाः प्रयतन्ते एतस्यां दिशि, तथापि अद्यावधि न कापि विसूचिका, व्याक्सीन् इति यद् उच्यते, सा विसूचिका न निर्मिता इदानीं कोरोनायाः कृते। अतः एव अयं जीवाणुः दुःखेन नमयितुं शक्यः। सुनाम इति जीवाणुः ज भवति सुखेन नमयितुं शक्यः। अर्थात् यः जीवाणुः सुखेन नमयितुं शक्यो भवति। यथा शीतज्वरादयः, शीतज्वरादिषु फ्लू इति यद् उच्यते, तत्र ये जीवाणवः भवन्ति तेषां निराकरणं सुखेन कर्तुं शक्यते। तो तत्र आलिसवच्छपसदृशानां जीवाणूनामपि चर्चा जायते। वस्तुतः कोरोना जीवाणु वा भूताणु वा इति अन्यः विषयः। प्रायः भूताणुः इति तस्य कृते प्रयोगो भवति, तत्र जीवाणुः नास्ति कोरोना, किन्तु तेषां जातिस्तु
समाना एव भवति। भूताणु जीवाणु ये तु रोगं वर्धयन्ति, महामारीं प्रथयन्ति, ते समे जीवाणवः भूताणवः अस्माभिः दूरीकर्तव्याः। अथर्ववेदे किमिदिन् इत्याख्यस्य जीवाणुरोपि चर्चा आयाति। तत्र पिङ्गनाम्नी औषधिः प्रार्थ्यते। किमिदिन् नामानं जीवाणोः व्यापादनाय सा औषधिः प्रार्थ्यते ऋषिभिः। एषः जीवाणु बुभुक्षितो जीवाणु मन्यते किमिदिन् इति। सायणमतानुसारं किमिदिन् नामा जीवाणुः सर्वदा वदति किमिदानीं किमिदानीम्, अर्थात किमिदानीं भोक्तव्यम्। अतः एतस्य नाम किमिदिन् इति सार्थकी भवति। वस्तुतः अयं बुभुक्षितः जीवाणुः अस्ति इति चर्चा मया इदानीं कृता। तत्र एतादृशः जीवाणोरपि चर्चा आयाति, येषां पश्चात् पदानि भवन्ति, पुरश्च मुखं भवति। येषां पश्चात् पदानि पुरतः पर्ष्णि पुरः मुखाः इत्येवम् अथर्ववेदे 8.6.15। एवम् अन्ये बहवः जीवाणवः चर्चिताः भवन्ति अथर्ववेदे। अवश्य नाम जीवाणुः स द्विमुखी जीवाणु वर्तते, एकं मुखम् अग्रे एकं च पश्चात्। चतुरक्षः चतुर्नेत्रयुक्तः जीवाणुः, पंचपदः पंचपादयुक्तः जीवाणु, अनंगुरः अंगुलिरहितः जीवाणु, नग्नकः नग्नः भवति यः जीवाणु स नग्नकः, पविनसः शिरसदृशो नासाजस्य स पविनसः भवति। अस्य पादाः पश्चात् भवन्ति, मुखम् ऊर्ध्वं भवति। एवमेव उरुण्डः इति नाम्ना कश्चन जीवाणुः प्रसिद्ध्यति। शिरोहीनः, उरुण्डः नाम शिरोहीनः जीवाणु। एवं कुकुलमुष्कः, रुक्षग्रीवः, रुक्षसदृशो ग्रीवाजस्य, खलजः, खले जायते इति खलजः। खल इत्युक्ते यत्र सस्यानां संग्रहः भवति, कृषकैः यत्र धान्यादीनां सस्यानां संग्रहः क्रियते यस्मिन् स्थाने तत् स्थानं खलः इति उच्यते। खले जायते इति खलजः। शकधूमजः, गोमयधूमात् जायते, यः जीवाणुः गोमयधूमात् जायते सः शकधूमजः। मट्मटः, यः जीवाणुः मट्मट शब्दं करोति सः मट्मटः। मलिम्लुच्छः, मलिनात् जायमानो जीवाणुः मलिम्लुच्छः। कृष्णः, कृष्णवर्णः जीवाणुः। स्तम्भजः, स्तम्भे जायते इति स्तम्भजः, स्तम्भात् जायमानः जीवाणुः। केशी, केशयुक्तः। एवमेव असुरः, असुरः नाम असुर इति नाम जीवाणुः, यः असून् प्राणान् गृह्णाति स असुरः। यथा कोरोना इति जीवाणुः भूताणुः वा, स असुरः, जातुदान इति वक्तुं शक्यते। क्रव्यादः, यः क्रव्यम् अर्थात मांसम अत्ति, क्रव्यम अत्ति इति क्रव्यादः, मांसभक्षणं करोति। अंडादः, यः अंडम् अत्ति स अंडादः। किस्केनः, यः किस्किस् शब्दं करोति स किस्केनः इति जीवाणुः। एवं केचन जीवाणवः पाकशालासु भवन्ति, अन्यत्र च सम्भवन्ति। औषधयः, अथर्ववेदे बहुविधानाम् औषधीनां वनस्पतीनां च चर्चा दृश्यते। अत्रादौ विशिष्य द्वयोः वनस्पत्योः पिङ्गवजयोः चर्चां कृत्वा अनन्तरम् अन्येषाम् औषधीनामपि चर्चा करिष्यते। एतस्मिन् प्रसङ्गे नामत्रयं मया अत्र संगृहीतम्। एकं नाम पिङ्गः, अपरं च वजः, अपरं च पिङ्गवजः। इदानीम् एतद्विचारणीयमस्ति यत् किम् एतानि नामानि एकामेव वनस्पतिं सूचयन्ति अथवा वनस्पतित्रयम्।
सायणमतानुसारं पिंगः नाम गुरुसर्षपः वजः श्वेतसर्षपश्च। सायण अथर्ववेद 866। एवं पिंगवजौ गुरुसर्षपः श्वेतसर्षपश्चेति। ग्रिफिथमथानुसारं पिंगः वजः च भिन्नं वनस्पतिद्वयं निर्दिशतः, जयोः गन्धः तीव्रो भवति। महतां रोगाणां निवारणे एतयोः महती भूमिका वर्तते। सर्षपस्य निवारणक्षमता वर्तते इति वयं जानीमः। इदानीं नासायां कोरोनाकालेपि जनाः तैलस्य प्रयोगं कुर्वन्ति। सर्षपतैलं जीवाणुघातकमपि भवति इति सर्वे जानन्ति। आयुर्वेदशास्त्रे तस्य उल्लेखः वर्तते। अन्येषां केषाञ्चित् विदुषां मतानुसारं पिंगः पिंगलवर्णो तथा वजश्च सर्षपः। तो एक एव वनस्पतिः, तत्र पिंगलवर्णः सर्षपः इति पिंगवज इत्यस्य अर्थः। एवं मिलित्वा च पिंगवजः पिंगलवर्णः सर्षपः इत्येवम् अर्थं बोधयति। पिंगवजः पिंगलवर्णः सर्षपः इत्युक्ते पीतसर्षपः। यथा भवन्तः अपि जानन्ति, एकः भवति कृष्णसर्षपः, एकः भवति पीतसर्षपः। एवं पिंगवजः एक एव वनस्पतिः, न तु वनस्पतिद्वयं, यः रोगनिवारको भवति। सायणग्रिफितयोः मतानुसारं प्रसूतिसमये महिला एतौ उग्रौ भेषजौ धारयेत्, जाभ्यां तस्याः सन्तानस्य रक्षा भवेत्। अथर्ववेद 8:6-20। सायणः वदति यद् एतौ उग्रौ भेषजौ भिन्नौ स्तः, पीतसर्षपः श्वेतसर्षपश्च। शातवल्यकरः अपि वदति यत् पिंगः तथा वजश्च औषधिद्वयं सूचयतः। कदाचित् सः एतदपि वदति यत् पिंगः नाम पिंगलवर्णः सूर्यः इति। वस्तुतः संक्रामकरोगनिवारणे सूर्यकिरणस्य महती भूमिका वर्तते। तो पिंगलवर्णः सूर्यः, प्रभातकालिकः सूर्यः रोगनिवारको भवति इति वयं सर्वे जानीमः। यदि प्रातःकाले सूर्यकिरणस्य सेवनं क्रियते तर्हि बहूनां संक्रामकरोगाणां निवारणं तेन भवति। इदानीमपि आधुनिकाः चिकित्सकाः एतन्मतं पोषयन्ति। अथर्ववेदे कश्चन उल्लेखः प्राप्यते, ये सूर्यं न तितिक्षन्ते एकस्य जीवाणोः विषये, अर्थात् ये जीवाणवः सूर्यं न सहन्ते। अतः सूर्यकिरणैः जीवाणुनिराकरणं भवितुम् अर्हति इति सर्वथा वक्तुं शक्यते। आधुनिकं विज्ञानमपि एतस्मिन् तथ्ये विश्वसिति यत् सूर्यकिरणैः बहवः जीवाणवो विनष्टाः भवन्ति। गंभीररोगनिराकरणे मनोबलस्यापि महती भूमिका भवति इति तथ्यम् अथर्ववेदे प्रतिपादितं वर्तते। उत्तममनोबलयुक्ताः रोगिणः शीघ्रं स्वस्थाः भवितुम् अर्हन्ति। इदानीमपि येषां कोरोना निवारणे येषां रोगिणां मनोबलं प्रबलं भवति ते शीघ्रमेव स्वस्थाः भवन्ति। मनोबलशरीरबलाभ्यां संयुक्तः योगः श्रेष्ठरोगप्रतिरोधक्षमताभिः भवति। एवम् आस्तिकभावाः अपि मनोबलं वर्धयन्ति। एते अपि गम्भीरसंक्रामकरोगनिराकरणे सहायकाः सन्ति। अपरं च स्तुतिप्रार्थनाभ्यां भावजगत् शक्तं भवति। मनुष्यस्य रोगनिरोधिनी शक्तिरपि तेन वर्धते। एतद्विषयेपि अथर्ववेदस्य ऋषयः जागरूकाः आसन्। एवम् अथर्ववेदस्य ऋषयः रोगनिरोधकक्षमतायाः उपर्युक्तैः तथ्यैः सुपरिचिताः आसन्निति नास्ति सन्देहावसरः। अस्मिन् प्रसङ्गे अथर्ववेदस्य इयं प्रार्थना अपि ध्यातव्या वर्तते, यत्र एवम् उच्यते, द्यावा पृथिवी श्रवणशक्तेः सुरक्षां कुरुताम्। एवमेव सूर्यः दर्शनशक्तिं वर्धयति तथा अग्निश्च तेजसः सम्पन्नतां विदधाति, अस्माकं सुरक्षां करोति। अथर्ववेदस्य ऋषयः अग्निं कथयन्ति, त्वं ओजस्वी वर्तसे, अस्मान् ओजो प्रयच्छ। ओजः
प्रयच्छ। त्वं शौर्यवान् असि, अस्मान् शौर्यं प्रयच्छ। त्वं बलसम्पन्नोऽसि, अस्मान् बलं प्रयच्छ। त्वं जीवनशक्तिसम्पन्नोऽस्ति, अस्मान् दीर्घायुः प्रयच्छ इत्यादि। एकस्मिन् मन्त्रे औषधेरुपयोगसमये ऋषिः कथयति, हे रोगिन्, अयं रसः भवते प्रदत्तः। अनेन शक्तिसम्पन्नः सन् 100 शरत्पर्यन्तम् आयुः प्राप्नोतु। रात्रेः सम्बन्धः निद्रया वर्तते। अनिद्रा भयानकः रोगो भवति। अनिद्राकारणात् बहवः रोगाः शरीरे समुत्पद्यन्ते। अतः अनिद्रा रोगकारिणी इति वक्तुं शक्यते। गभीरा निद्रा स्वास्थ्यं वर्धयति। निद्रा स्वास्थ्यवर्धनी वर्तते इति वक्तुं शक्यते। एवं कथ्यते यत् निद्रायां मनुष्यो न जीवितो भवति न मृतः। अथर्ववेदे 6:46-1। उत्तमनिद्राभावे उन्मादरोगः भवति, अन्येपि बहवः रोगाः भवन्ति। एवमपि कथ्यते यद् वयम् औषधिं जानीमः, त्वम् उन्मादरहितो भविष्यसि, अहम् उपचारं करिष्यामि। मया तो केवलं मन्त्राणाम् आशयः उच्यते, न तु मन्त्रान् वदामि। अथर्ववेदः 6:1-1-1-2। निद्राभावे अनेके मानसिकाः स्नायुरोगाश्च सम्भवन्ति। ऋषिः रात्रिं कथयति, हे रात्रिन्, आदौ त्वं मां स्वस्य आश्रये नय, तत्पश्चात् माम् उषः कालस्य आश्रयं प्रापय। अथर्ववेद 19:48-2। ऋग्वेदे रात्रिः उषा च सहदर्जोस्तः इति वर्णनम् उपलभ्यते। ज्येष्ठा भगिनी रात्रिः गच्छति, कनिष्ठा भगिनी उषा आगच्छति। अथर्ववेदे ऋषिः अग्रे कथयति, उषा स्वाश्रये स्थापयित्वा पश्चात् दिनस्य आश्रये समर्पय। दिनमस्मान् पुनः भवते अर्पयिष्यति। तत्रैव अथर्ववेदे 48:2। अथर्ववेदस्य ऋषयः बहूनां रोगाणां तथा तन्निवारकौषधीनां विषये जानन्ति स्म। यथा गिलोय अथवा गुडुचि रोगनिरोधिनी वर्तते। एषा वनस्पति रोगनिरोधिनीं शक्तिं वर्धयति इति प्रमाणं तत्र उपलभ्यते। अथर्ववेदे पिप्पलिनाम्नः औषधस्य प्रयोगः अथर्ववेदस्य समये आसीत्। तथा च आधुनिककालेपि वैद्याः तस्य प्रयोगं कुर्वन्ति। त्रिकटुमध्ये पिप्पल्याः ग्रहणं भवति इति यथा भवन्तः जानन्ति। अथर्ववेदे उक्तमस्ति यत् एषा पिप्पली नाम्नी औषधिः जीवनाय निरोगताप्रदाने दीर्घायुष्यप्रदाने च समर्था वर्तते। अथर्वणः अस्मिन् सूक्ते पिप्पली स्वयं वदति, यः कोऽपि प्राणी अस्माकं सेवनं करिष्यति सः कदापि नष्टो न भविष्यति, अर्थात् न मरिष्यति। एवमेव एकत्र एतदपि वक्तव्यम् उपलभ्यते, यत्र ऋषिः प्रार्थयति, हे औषधि, त्वां प्रथमम् असुराः निर्मितवन्तः, ततो जगतां हिते देवैः तव उद्धारः कृतः। तद् औषधेः निर्माणम्, आविष्कारः, उद्भावनं वा यत्किञ्चित् भवतु, असुरैः
कृतम् अनन्तरं तस्याः औषधेः उद्धार एव देवैः कृत इति तत्र प्रमाणं वर्तते। जगतां हिताय तैः तस्याः उद्धारः कृतः। एतद् वक्तव्यं महत्त्वपूर्णं वर्तते। आदौ अस्य ज्ञानं देवानामपि नासीत्, कथनस्य तात्पर्यमस्ति, अनन्तरम् अभवत्। अत्र देवपदेन वस्तुतः मनुष्यः ग्राह्यः इति व्याख्याकाराः वदन्ति। अर्थात् असुराः पूर्वम् औषधिं ज्ञातवन्तः, अनन्तरं मनुष्याः ज्ञातवन्तः इत्यर्थः। एवं वक्तव्यं यत् आदौ अस्य ज्ञानं मानवानामपि नासीत्, अनन्तरं तेषां ज्ञानम् अभवत्। अस्य मर्त्यसमाजस्य मरणधर्माणो जनाः शरीरस्य सर्वेषां मङ्गानि प्रति जागरूकाः आसन्, इदानीमपि सन्ति। मुखे अस्माकं वाणी, नासायां प्राणाः, नेत्रेषु दृष्टिः, कर्णयोः श्रवणशक्तिः एवम् अन्येषु अङ्गेषु विशिष्टाः शक्तयः भवन्ति। एवं श्वेतवर्णरहिताः केशाः सौन्दर्यपूर्णाः भवन्ति इति तथ्यं तत्र समक्षम् आयाति। एतेन स्पष्टीभवति यत् जनाः दीर्घजीविनः आसन्। श्वेतकेशाः प्रायः वृद्धा एव भवन्ति, वार्धक्यं यावत् जनाः जीविताः भवन्ति स्म इति तत् प्रमाणं तत्र उपलभ्यते। एवमेव स्वस्थदीर्घायु स्वास्थ्यनिमित्तं दीर्घायुनिमित्तं च जीवनस्य एकम् आचारशास्त्रम् अपेक्षते जीवनस्य कृते। योगध्यानप्राणायामानां सम्यक् अवबोधनम् अपेक्षते तत्र स्वास्थ्यमयजीवनाय। रुग्णे सति च अनुभूतं चिकित्साविज्ञानम् अपेक्षते। यदि कश्चन रुग्णो भवति तन्निराकरणार्थम् अनुभूतं किमपि विशिष्टं चिकित्साविज्ञानम् अपेक्षते। अथर्ववेदस्य समाजे ते च सर्वे उपायाः आसन् ये रोगेभ्यः रक्षणे सहायकाः भवन्ति। दिवसः श्रमकालश्च भवति, रात्रिश्च विश्रामकालः, यदा प्राणिनः विशिष्य मानवाः निद्रां गच्छन्ति। ये च ऋषयः आदिनं श्रमं कृत्वा श्रान्ताः भवन्ति स्म, ते रात्रौ निद्रामपि कुर्वन्ति, किन्तु ते रात्रौ ध्यानं कुर्वन्तः दृश्यन्ते। ध्यानमपि कुर्वन्ति रात्रौ। तत्र निद्रया यः विश्रामः भवति तत् ध्यानेनापि भवितुम् अर्हति इति तत् तात्पर्यं कदाचित्। एकस्मिन् सुन्दरे मन्त्रे एतदुक्तम् अस्ति, हे रात्रि, भवत्याः अन्धकारः पृथिव्याः पितृलोकं यावत् व्याप्तो वर्तते। कर्मठाः प्राणिनः अपि रात्रौ शयनाः भवन्ति। अथर्ववेदः 1947:1-2। रात्र्या सह ऋषेः अयं संवादः अपि रमणीयः वर्तते। अत्र स्वास्थ्यजीवनाय स्वस्थजीवनाय वा अतीव व्यवस्थिता दिनचर्या आवश्यकी। एवमेव व्यवस्थिता रात्रिचर्या अपि अपेक्षते। चरकेन उक्तं, जगति न कोऽपि एतादृशो वनस्पतिः वर्तते यः औषधिर्नास्ति। ऋग्वेदे वनस्पतयः देवरूपेण स्वीकृताः, अतस्ताः नमस्क्रियन्ते। अथर्ववेदेपि अस्याः परम्परायाः विकासो दृश्यते। ऋषयः वनस्पतिम् औषधिंश्च नमस्कुर्वन्ति। अत्र नैकानि भौतिकानि कारणान्यपि भवितुं शक्नुवन्ति। प्रथमं च कारणम् एतद् भवेत्, वनस्पतयः अनवरतं प्राणवायुं ददति। प्राणवायु इत्युक्ते ऑक्सीजन इति उच्यते। ऋग्वेदे, अथर्ववेदे तथा उपनिषत्सु प्राणस्य या महत्ता वर्णिता वर्तते। एवं
तत्र प्राणाश्च सर्वस्वभूताः भवन्ति इति प्रमाणं वेदोपनिषत् पुराणग्रन्थेषु उपलभ्यते। नैकासाम् औषधीनां ज्ञानम् अथर्ववेदऋषयः वस्तुतः ये जनजातयः वनवासिनः आसन् तेभ्यः एव प्राप्तवन्तः। एतत् स्वाभाविकमेव, ये वने निवसन्ति तेषाम् अनुभवेन कः वनस्पति कस्य रोगस्य शमने सहायकः भवति इति ते आदौ जानन्ति। जनजातयः ये आदिवासिनः वनवासिनः तेभ्यः अथर्ववेदऋषिभिः एतद् ज्ञानं प्राप्य स्वग्रन्थे तस्य उल्लेखः तैः कृतः। अथर्ववेदस्य एकस्मिन् मन्त्रे किरातकुमार्याः विषये चर्चा आयाति। सा विषस्य कृते औषधस्य अन्वेषणं करोति इति तत्र उल्लेखः दृश्यते। एवं इयम् औषधिः किरातैः अन्विष्टः स्यादिति तत्र विद्वांसः वदन्ति। वस्तुतः अथर्ववेदस्य ऋषयः सर्वाभ्यः दिशाभ्यः ज्ञानं स्वीकुर्वन्ति स्म। इयं परम्परा ऋग्वेदस्यापि अस्ति। ऋग्वेदस्य ऋषयः सर्वत्र यत्र ज्ञानम् उपलभ्यते ततः ज्ञानं संगृह्य ऋग्वेदे तस्य पल्लवनं तैः ऋषिभिः कृतं। ऋग्वेदे सर्वाभ्यः दिशाभ्यः श्रेष्ठज्ञानप्राप्तये स्तुतिः उपलभ्यते। प्राचीन वनस्पतीनाम् आधुनिके अद्यतने सन्दर्भे यथा राष्ट्रानुकूललोकमङ्गलकार्येषु उपयोगः भवेत् तदर्थं प्रयासः अस्माकं ऋषिभिः कृतः। तस्य उपयोगः अस्माभिः इदानीं कर्तव्यः। आधुनिके विज्ञाने रोगाणाम् अनेकाः औषधयः सन्ति, किन्तु नित्यं नवीनाः रोगाः वर्धन्ते। तेषां नवीनानां रोगाणां कथं निराकरणं भवेत् इति इदानीमपि आधुनिकचिकित्सकानां चिन्ता परिवर्ति। यथा कोरोना रोगः इदानीम् आगतः, विज्ञानं चिकित्साविज्ञानं एतद् समृद्धमस्ति, तथापि एतस्य रोगस्य कृते इदानीम् औषधिरस्माकं नास्ति, अस्माकं सविधे नास्ति। वस्तुतः प्राचीन आयुर्विज्ञानेन सह अस्माकं यः पुरातनः सम्बन्धः आसीत् सः अद्यत्वे विच्छिन्नः। प्राचीनतायाः उपेक्षा क्रियते इदानीं। तत्र प्राचीनशास्त्राणाम् उपहासोऽपि जायते। भारतवासिनः स्वयमेव तत्र कारणभूताः सन्ति प्राचीनतायाः उपेक्षायां। ते जो स्वकीय आधारभूतम् आयुर्विज्ञानं भवति तस्मात् ते विच्युताः सञ्जाताः इति प्रतीयते। अस्य आयुर्विज्ञानस्य प्राचीन आयुर्विज्ञानस्य प्रस्थानबिन्दुः वैदिकवाङ्मयो वर्तते। तत्र ऋग्वेद अथर्ववेदयोः रचनाकाले भारते या चिकित्साविज्ञानस्य विकसिता परम्परा आसीत्, तया परम्परया परिचिताः सन्तः आधुनिकाः चिकित्सकाः यदि स्वानुसन्धानं कुर्युः तर्हि मानवस्य कल्याणम् अवश्यमेव भवेत्। वस्तुतः आनन्देन पूर्णा ते च ऋषयः बृहत्तरमानवतायाः तथा सुखसम्पन्नस्य आरोग्यमयविश्वस्य च मधुरैः अभिलाषैः सम्पन्नाः आसन्। अतः तेषां ऋषीणां यः सङ्कल्पः आसीत्, जं सङ्कल्पं स्वीकृत्य तैः ऋषिभिः चिकित्साविज्ञानं संवर्धितं।
तस्य विज्ञानस्य अन्वेषणं पुनरन्वेषणम् अनुसन्धानं कृत्वा आधुनिकैः चिकित्साविज्ञानिभिः यदि प्रयासः क्रियते तर्हि न केवलं भारतस्य किन्तु सम्पूर्णविश्वस्य कल्याणं भवेत् इत्येवं उक्त्वा अहं स्वकीयं वक्तव्यम् उपसंहरामि।